नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः ज्ञानकर्मसन्न्यासयोगमिति चतुर्थ दशकात् समुद्धृतः प्रथमः श्लोकः अहमत्र पठामि। पूर्वस्मिन् कर्माध्याये विशदीकृतानि कर्मयोगतत्त्वानि अधिकतया विशदीकरोति भगवान् कृष्णः। ततः परं स्व अवतारतत्त्वं चातुर्वर्ण्यं कर्माकर्मरहस्यानि यज्ञप्रयोजनानि च विशदीकरोति अस्मिन् अध्याये। श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययं विवस्वान् मनवे प्राह मनुरिक्ष्वाकवे ब्रवीत्। अथ श्लोकस्य पदच्छेदः। भगवान् उवाच इमं विवस्वते योगं प्रोक्तवान् अहम् अव्ययं विवस्वान् मनवे प्राह मनुः इक्ष्वाकवे अब्रवीत्। अनन्तरं श्लोकस्य अस्य अन्वयः। अव्ययम् इमं योगम् अहं विवस्वते प्रोक्तवान् विवस्वान् मनवे प्राह मनुः इक्ष्वाकवे अब्रवीत्। अन्ते श्लोकस्य सारांशश्च। नाशरहितम् इमं कर्मयोगं पूर्वम् अहं सूर्याय उपदिष्टवान्। आदित्यः योगमिमं स्वपुत्राय मनवे मनुश्च स्वपुत्रम् इक्ष्वाकुं च उपदिशति स्म। धन्यवादः।